तत्र तस्यासीदन्ते वसतामन्यतमः सन्ततपरिचरणपरायणो गिरिनामा विनेयाग्रणीः। प्रथमं पदविभागं करोमि। तत्र तस्य आसीत्, यत्र यत्र सन्धिः अस्ति सन्धिविभागं करोमि तावत् लिखन्तु, पर्याप्तं। सर्वे शब्दाः लेखनीयाः न सन्ति। यत्र सन्धिः अस्ति वदामि तत्र लिखन्ति चेत् पर्याप्तं। तत्र तस्य आसीत् अन्ते वसताम् अन्यतमः, अन्ते वसताम् अन्यतमः सन्ततपरिचरणपरायणः गिरिनामा विनेयाग्रणीः। तो शंकराचार्याः तत्रैव विद्यापीठं गुरुकुलं कृत्वा छात्रान् पाठयन्तः आसन्। तेषां बहवः छात्राः आसन्। छात्रः इत्यर्थे एकः शब्दः अस्ति अन्तेवासी, अन्तेवासी। तस्मिन् अर्थे अन्ते वसन् इत्यपि शब्दः अस्ति। शत्रन्तं रूपम् अन्ते वसन्। अन्ते वसन्तः नाम छात्राः। अन्ते वसन्तः ये सन्ति तेषु अन्यतमः, अन्ते वसताम् अन्यतमः। तेषां शिष्याः बहवः आसन्, तेषु शिष्येषु एकः स्पेशल् अस्ति। अतः तस्य अन्ते वसताम् अन्यतमः अस्ति। तस्य नाम किमिति चेत् गिरिः। गिरिनामा एकः अन्तेवासी। तस्य वैशिष्ट्यं किमिति चेत् सः सन्ततपरिचरणपरायणः। सन्ततं नाम सर्वदापि सः परिचरणं करोति। परिचरणं नाम सेवा। सर्वदा गुरुसेवायामेव सः परायणः, तत्परः। सर्वदा शंकराचार्याणां सेवायां सः तत्परः। अतः सन्ततपरिचरणपरायणः, सर्वदा सेवायां तत्परः एकः शिष्यः अस्ति। तस्य नाम गिरिः। गिरिः इति नाम यस्य सः गिरिनामा, गिरिनामा, गिरिनामकः इति अन्यः शब्दः। गिरिनामकः कश्चन विनेयाग्रणीः। विनेयः शिष्यः। शिष्याणां मध्ये सः अग्रणीः, शिष्याणाम् अग्रे तिष्ठति। शिष्याणाम् अग्रणीः, विनेयाग्रणीः कश्चन अस्ति। तस्य नाम किं? गिरिः। ज्ञातमभवत् वा? अन्ते वसताम् अन्यतमः। अन्ते वसन् नाम शिष्यः, छात्रः। छात्राणां मध्ये अन्यतमः। अन्यतमः, अन्यतरः इति शब्दद्वयमस्ति। द्वयोर्मध्ये एकः इति वक्तुम् अन्यतरः। रामः लक्ष्मणः द्वौ स्तः। रामः रामलक्ष्मणयोः अन्यतरः, लक्ष्मणः रामलक्ष्मणयोः अन्यतरः। नमस्वा। भरतः दशरथस्य पुत्रेषु अन्यतमः। तरशब्दस्य प्रयोगः कदा करणीयः? द्वयोर्मध्ये एकः इत्यर्थः। तमशब्दस्य प्रयोगः बहूनां मध्ये एकः। किं भावनायाः स्पष्टता अस्ति वा? इಬ್ಬರಲ್ಲಿ ಒಬ್ಬ। अन्यतमः बहूनां मध्ये, त्रयाणाम् अथवा इतोपि अधिकानि। यदि शंकराचार्याणां शिष्याः बहवः सन्ति, तेषु शिष्येषु अन्यतमः। अन्ते वसताम् अन्यतमः अस्ति। तस्य नाम गिरिः। अतः सः गिरिनामा। सः कीदृशः? विनेयाग्रणीः। शिष्याणां मध्ये सः अग्रणीः, लीडर् इव अस्ति, तादृशः। तस्य स्वभावः कः इति चेत् सन्ततपरिचरणपरायणः। सर्वदा सेवां कर्तुं सः तत्परः अस्ति। तादृशः एकः शिष्यः आसीत्। स्पष्टमभवत् वा नागराजमहोदय? अग्रे इत्युक्ते सन्ततपरिचरणं करोति इति उक्तवान् किल। कथम् इति चेत् यो हि यः गिरिः, यः गिरिः अस्ति सः, यो हि यः जनः गुरौ सुप्ते स्वपिति।
एषः सर्वदा गुरोः सेवां करोति। तर्हि कदा निद्रां करोति? गुरौ सुप्ते सति। अत्र सर्वत्र सत्सप्तमी प्रयोगः। गुरौ सुप्ते सति। गुरुः यदा निद्रां करोति तदनन्तरम् एषः निद्रां करोति। गुरौ सुप्ते सुपिति। गुरुः यदा सुप्तः भवति तदनन्तरम् एषः स्वपिति निद्रां करोति। अप्रबुद्धे एव प्रबुध्यते। अत्रापि महोदय अप्रबुद्धे पदविभागं कुर्मः चेत् अप्रबुद्धे एव प्रबुध्यते। कदा उत्तिष्ठति इति चेत् गुरुः उत्थाय उत्तिष्ठतु भो शिष्य उत्तिष्ठतु भो शिष्य इति करणीयं नास्ति। अप्रबुद्धे एव गुरौ। गुरुः इतोपि न उत्थितवान् तदा एव अप्रबुद्धे एव गुरौ एषः प्रबुध्यते, उत्तिष्ठति, जागरितः भवति। पश्यन्तु, शयनं कदा इति चेत् गुरुः यदा निद्रां करोति तदनन्तरं शयनम्। उत्थानं कदा इत्युक्ते गुरुः इतोपि न जागरितः तत्पूर्वमेव एषः उत्तिष्ठति। अतः अप्रबुद्धेव प्रबुध्यते। प्रक्षालनाय सलिलं नयति। गुरोः मुखप्रक्षालनाय किं करोति सः? सलिलम् आनयति। प्रक्षालनाय सलिलं, सलिलं नाम जलं, जलं सः नयति। दन्तानां धावनाय काष्ठम् अर्पयति। दन्तधावनं करणीयं किल? तदर्थं टूथब्रश् आवश्यकं। तदा किम् आसीत्? टूथब्रश् नासीत्। अतः दन्तधावनाय काष्ठम् अर्पयति। वृक्षकाष्ठमस्ति किल? इदानीमपि प्राचीनाः तदेव स्वीकृत्य एवं कुर्वन्तः भवन्ति न वा? दन्तधावनाय किं करोति? काष्ठम् अर्पयति। स्वीकुर्वन्तु इति तद्ददाति। दन्तधावनाय काष्ठम् अर्पयति। स्नातः, स्नाते वासः उपहरति। स्नातः स्वयं स्नानं कृत्वा, प्रथमं सः शिष्यः स्नानं करोति, स्वयं स्नातः भूत्वा, स्नातः कृतस्नानः, स्नातः सः गुरौ स्नाते सति। गुरुः यदा स्नानं कृतवान् भवति तदा वासः उपहरति। वासः नाम अत्र वस्त्रम् इत्यर्थः। वासः इति अकारान्तशब्दः अस्ति। मङ्गळूरुनगरे मम वासः, एषः सः वासः न, वासस् इति शब्दः। वासः वाससि वासांसि, वासांसि जीर्णानि यथा विहाय इति भगवद्गीतायामस्ति किल? वासांसि नाम वस्त्राणि। अत्र वासः उपहरति नाम वस्त्रम् आनयति। कथम् अभवत् वा? स्वयं स्नातः सन् गुरौ स्नाते सति वासः उपहरति। तस्मै गुरवे वस्त्रम् आनीय ददाति। उपहरति, आनयति। वासः उपहरति। किमर्थम् इति चेत् शरीरमार्जनाय, शरीरस्य मार्जनाय गुरोः निमित्तं सः वस्त्रम् आनयति शरीरमार्जनाय। कल्पयति उच्चम् उत्तमम् आसनं। गुरुः स्नानानन्तरं ध्यानं करोति, तपः करोति। तदर्थम् एषः शिष्यः तस्मै उत्तमम् उच्चम् आसनं कल्पयति। उन्नतं पीठम् आनीय स्थापयति। अत्र उपविश्य सन्ध्यावन्दनं क्रियताम्। अतः कल्पयति उच्चम् उत्तमम् आसनम्। अनन्तरम् उक्तं शृणोति। गुरुः यद्यद् वदति तत्सर्वमपि एषः शृणोति। न प्रतिवक्ति किञ्चित्, किमपि प्रतिवचनं न वदति। इत्युक्ते एतद् किमर्थम्, एवं किमर्थं करणीयम् इति न। गुरुः यद्वदति सर्वमपि विना प्रतिवचनं शृणोति। अतः न प्रतिवक्ति, प्रतिवदति, वक्ति नाम वदति इत्येव। सर्वं शृणोति, न किञ्चित् प्रतिवदति। गच्छति, अनुगच्छति। गुरौ गच्छति सति, पुनः सप्तमी प्रयोगः गच्छन् इत्यस्ति किल? गुरौ गच्छति सति, गुरुः गच्छति चेत् एषः पृष्ठतः अनुगच्छति।
गुरौ गच्छति अनुगच्छति अत्र गच्छति इति गच्छन्निति शस्त्रन्तरूपस्य सप्तमी एकवचनं गुरौ गच्छति सति एषः अनुगच्छति पुनः गुरौ तिष्ठति च तिष्ठति प्रथमं तिष्ठति इति यदस्ति शत्रुप्रत्ययान्तरूपं गुरुः यदा तिष्ठति तदा तिष्ठन् गुरुः एषः आगच्छन् शिष्यः गुरौ तिष्ठति सति एषः अपि तिष्ठति आसीने आस्ते अत्रापि तथैव आसीने इति भवेत् पदविभागं कुर्मः चेत् गुरुः यदा आसीनः भवति आसीनः उपविष्टः भवति सिंहासनासीनः इति वदामः किल यदा सः उपविष्टः भवति गुरौ आसीने सति एषः अपि आस्ते आस्ते नाम उपविशति तदपि कथम् इति चेत् तदनुज्ञातः गुरुः अनुमतिं ददाति चेत् भवान् अपि उपविशतु इति गुरुः वदति चेत् गुरोः आज्ञां स्वीकृत्य उपविशति सः ज्ञातम् अभवत् वा तर्हि आसीने आस्ते तदनुज्ञातः स्विन्ने बीजयति गुरुः कदाचित् स्विन्नः भवति नाम तस्य शरीरे स्वेदः आगच्छति स्विद्यति इति क्रियापदं स्विद्यति स्वेदः आगतः अस्ति सः उच्यते स्विन्नः स्विन्नः गुरुः स्विन्नः भवति चेत् एषः किं करोति एवं बीजयति वायुं ददाति गुरौ स्विन्ने सति एषः गिरिः किं करोति बीजयति व्यजनं वा वस्त्रं वा गृहीत्वा सः एवं बीजनं करोति स्विन्ने बीजयति श्रान्ते चरणौ संवाहयति गुरुः कदाचित् श्रान्तः भवति तदा उपविशतु इत्युक्त्वा चरणसंवाहनम् एवं करणं चरणसंवाहनं करोति अतः श्रान्ते चरणौ संवाहयति एतावदुक्त्वा कविः वदति किं बहुना बहु उक्त्वा किं प्रयोजनं किं बहुना काले काले यद्यद् भवति हितं गुरोः तस्मिन् तस्मिन् काले गुरोः यत् यत् हितं भवति तत्सर्वमपि अनुक्तः एव विदधानः अनुक्तः एव वक्तव्यमित्येव नास्ति गुरोः यदा यदा यद्यद् आवश्यकं भवति तत्सर्वमपि गुरुः न वदति चेदपि गुरुणा अनुक्तः एव विदधानः कुर्वन् आचरन् विदत्थे इत्यस्य शानच् प्रत्ययान्तं रूपं विदधानः इति भवति कुर्वन् गुरुः न वदति चेदपि तत्सर्वमपि कुर्वन् एषः गुरोः अक्षय्य कृपा कटाक्ष वीक्षा पात्रीभूतः आसीत् एवं निरन्तरं सेवां करोति इति कारणतः गुरोः कृपा कटाक्षः तस्मिन् आसीत् कीदृशः कृपा कटाक्षः इति चेत् अक्षय्यः क्षयरहितः अक्षय्यः अक्षय्यः कृपा कटाक्षः अक्षय्य कृपा कटाक्ष वीक्षा कटाक्ष शब्दस्य अर्थः नेत्रयोः अन्त्यभागः तेन एव पश्यति सः कृपया अतः कृपा कटाक्ष वीक्षायाः पात्रं पात्रीभूतः सन् सः आसीत् गुरोरक्षय्य कृपा कटाक्ष वीक्षा पात्रीभूतः आसीत् कः आसीत् गिरिः अथैवं सति कस्मिंश्चिदाहनि अध्यापनप्रवृत्ते यतिसप्तमे भक्तोत्तमं गिरिनामानं विनेयं स्वीयवसनशोधनाय नदीगतं प्रतीक्ष्य पाठप्रारम्भाय विलम्बमाने पर्याप्तम् अनन्तरं वदामि कदाचित् एवं सति
एवं दिनानि गच्छन्ति सन्ति तदा कदाचित् एवं सति कस्मिंश्चित् आहनि कस्मिंश्चित् दिने आहनीति शब्दः आहनि नाम दिने कस्मिंश्चित् दिने किं दिनं कस्मिंश्चित् यत्किञ्चित् दिनम् अतः कस्मिंश्चित् दिने अध्यापन प्रवृत्ते यति सप्तमे यतिः जानीमः वयं यति सप्तमः यति श्रेष्ठः यति श्रेष्ठः नाम अत्र कः शङ्कराचार्यः शङ्कराचार्यः यति सप्तमः अध्यापन प्रवृत्तः आसीत् अध्यापनं कर्तुं पाठनं कर्तुं सः प्रवृत्तः आसीत् तो कस्मिंश्चित् दिने शङ्कराचार्यः पाठनं कर्तुं प्रवृत्तः आसीत् प्रश्नमभूत् वा कस्मिंश्चित् दिने यति सप्तमे पाठनप्रवृत्ते सति अन्वयः तथा करणीयः यति सप्तमे पाठनप्रवृत्ते सति तन्मध्ये तस्य शिष्यः अस्ति कः शिष्यः सः गिरिः सः इदानीम् अत्र कक्षायां नास्ति कुत्र गतवान् अस्ति शिष्यः नदीं गतवान् अस्ति किमर्थं गतवान् अस्ति सः इति चेत् वस्त्रशोधनाय वस्त्रप्रक्षालनाय गतवान् अस्ति अतः इदानीं वदति भक्तोत्तमं गिरिनामानं गिरिः अस्ति किल सः भक्तोत्तमः शिष्योत्तमः अपि सः भक्तोत्तमः तं भक्तोत्तमं गिरिनामानं गिरिः इति नाम यस्य सः गिरिनामा गिरिनामानं गिरिनामकं शिष्यं विनेयं विनेयः पूर्वमुक्तवानस्मि शिष्यः इत्यर्थः तं विनेयं स्वीयवसनशोधनाय नदी गतं सः नदीं गतवान् अस्ति नदी गतः किमर्थं नदीं गतवान् अस्ति स्वीयवसनशोधनाय स्वस्य वस्त्रस्य प्रक्षालनाय स्वीयवसनशोधनाय स्वस्य वस्त्रस्य प्रक्षालनाय नदीगतं प्रतीक्ष्य सः नदीं गतवान् अस्ति पाठस्य आरम्भः करणीयः किन्तु गिरिः इतोपि न गतवान् कुत्र गतवान् अस्ति सः नदीं गतवान् अस्ति किमर्थं गतवान् अस्ति स्वीयवसनशोधनाय तदर्थं किं कृतवान् सः किञ्चित् कालं प्रतीक्षां कृतवान् वयं कदाचित् तथा कुर्मः किल कक्षायां सर्वे नागताः चेत् सः नागतवान् शनैः महोदय 5 निमेषान् प्रतीक्षां कुर्मः इति चिन्तयामः कदाचित् एवमेव एषः प्रतीक्षां कृतवान् प्रतीक्ष्य पाठप्रारम्भाय विलम्बमाने सति पाठस्य आरम्भमेव न कृतवान् पाठस्य प्रारम्भं कर्तुं विलम्बं कृतवान् पाठप्रारम्भाय विलम्बमाने सति यदा शङ्कराचार्यः विलम्बं कृतवान् पाठस्य आरम्भं कर्तुं विलम्बं कृतवान् पाठस्य आरम्भं न कृतवान् तदा पद्मपादः तस्य अन्यः एकः शिष्यः अस्ति तस्य शिष्यस्य नाम पद्मपादः स्मरणीयमस्माभिः शङ्कराचार्याणां प्रधानतया 4 शिष्याः के के स्मरन्ति वा पद्मपादः सुरेश्वरः तोटकाचार्यः हस्तामलकाचार्यः एवं 4 प्रधानाः शिष्याः तत्र एकः प्रधानः शिष्यः पद्मपादः अतः पद्मपादः तदर्थ विलम्बम् असहमानः गिरेः निमित्तं विलम्बं कुर्वन् अस्ति सः नागतवान् इति पाठस्य आरम्भं न करोति शङ्कराचार्यः अतः तस्य सहना न भवति तदर्थ विलम्बं नाम गिरिनिमित्तकः यः विलम्बः अस्ति तं विलम्बम् असहमानः सोढुम् अशक्तः सः पाठस्य आरम्भस्य विलम्बं कुर्वन् अस्ति पाठस्य आरम्भे यः विलम्बः जातः तं विलम्बम् असहमानः
पाठस्य आरम्भे यः विलम्बः जातः अस्ति तं विलम्बम् असहमानः पद्मपादः पद्मपादः तदर्थविलम्बम् असहमानः भगिनी 32ನೇ ಪೇಜಿನಲ್ಲಿ ಮೇಲಿನಿಂದ 2ನೇ ಸಾಲು ಪದ್ಮಶ್ರೀ ಭಗಿನಿ ಗೊತ್ತಿದಾ तदर्थविलम्बम् असहमानः सः वाक्यम् उक्तवान् किम् उक्तवान् गुरो गरीयसी गिरेः अस्ति भवति भक्तिः गिरिः अस्ति किल तस्य गिरेः भवति भक्तिः अस्ति अत्र भवति इत्यस्ति किल क्रियापदं न भवान् भवन्तौ भवन्तः इति शब्दः अस्ति किल तस्य सप्तमी विभक्ति एकवचनं भवति त्वयि इत्यर्थः भवति गिरेः भक्तिः अस्ति कियती भक्तिः अस्ति गरीयसी भक्तिः अस्ति महती भक्तिः अस्ति गरीयसी गिरेः भवति भक्तिः अस्ति अहं पदविभागं कृत्वा वदन्नस्मि भवति भक्तिः इति अविवादविदितं भवति तदनुगुणं च सः चेष्टते अतः भवतः विषये गिरेः गरीयसी भक्तिः अस्ति इति तु अविवादविदितं तस्मिन् विषये विवादः एव नास्ति अविवादतया एतद् विदितम् अस्ति अविवादविदितं परिगतवती अविवादविदितं विवादः एव यथा न स्यात् तथा विदितमस्ति तत्र विवादः एव नास्ति तस्य भक्तिः अस्ति वा इति कोऽपि विवादं करोति वा नास्ति अविवादविदितम् अविवादेन विदितमस्ति विवादेन विदितमस्ति किमिति चेत् गिरेः भवति महती श्रद्धा अस्ति स्पष्टमभवत् वा गिरेः भवति गरीयसी भक्तिः अस्ति इति अविवादविदितं भवति विवादं विना अत्र प्रश्न एव नास्ति इति वदामः किल आ विषयದಲ್ಲಿ प्रश्ने ಇಲ್ಲ ಅಂತ अतः गिरेः भवतः विषये भक्तिः अस्ति इत्यत्र विवादः एव नास्ति एवं तद् विदितम् अस्ति तदनुगुणं च सः चेष्टते सदा परिचरणे अत एव तस्य महती भक्तिः अस्ति तदनुगुणमेव सः चेष्टते व्यवहारं करोति इत्युक्ते सर्वदापि भवतः परिचरणे सेवायां सः किं करोति चेष्टते प्रवृत्तः भवति तत् कथं प्रवृत्तः भवति पूर्वतनपृष्ठे वर्णितमस्ति गुरोः उत्थानात् पूर्वमेव उत्तिष्ठति गुरोः शयनानन्तरं शयनं करोति स्नानार्थं वस्तूनि आनीय स्थापयति दन्तधावनाय काष्ठम् आनीय अर्पयति सर्वं वर्णितमस्ति पूर्वम् अतः सः महती भक्तिः तस्मिन् अस्ति इति तद्वदेव चेष्टते तत्र संशयः एव नास्ति अतः वदति तत् अग्रे तत् अयम् अधिकारी परं शुश्रूषायां न मंदबुद्धिः अध्ययने छात्राः भवन्ति किल छात्राणां मध्ये परस्परम् असूया कथं भवति तद्वत् अत्र अस्ति पद्मपादः गिरेः विषये वदन् अस्ति तत् अयं शुश्रूषायां परम् अधिकारी शुश्रूषा नाम सेवा सेवाकार्ये एषः योग्यः अधिकारी अधिकारी नाम तदर्थं सः योग्यः सेवाकार्यं कर्तुं योग्यः तत्र सम्यक् सः करोति एकक्षणेनापि विलम्बं न करोति सेवाकार्ये अयं परम् अधिकारी निश्चयेन एषः अधिकारी अस्ति योग्यः अस्ति न अध्ययने अध्ययने सः अधिकारी नास्ति किमर्थमिति चेत् मन्दबुद्धिः इति अस्ति किल सः किञ्चित् मन्दबुद्धिः मन्दबुद्धिः अध्ययने न अधिकारी परिचरणे शुश्रूषायां केवलम् अधिकारी तदर्थं ततः तत्स्थाने स्तम्भः एव अयं विनियुज्यत अतः किं करणीयमिति चेत्
तदर्थं प्रतीक्षाकरणं नावश्यकं। तदा कक्षायां 10 जनाः भवेयुः इत्यस्ति, 9 एव जनाः सन्ति, चिन्ता करणीया नास्ति। अत्र एकः स्तम्भः अस्ति किल, एषः स्तम्भः एव तस्य स्थाने विनियुज्यताम् इत्युक्ते एतं स्तम्भमेव गिरिः इति चिन्तयतु। तस्मात् कारणात् एषः स्तम्भः एव तत् स्थाने गिरेः स्थाने विनियुज्यताम्। अत्र विनियोगः नाम एवं गिरिः अत्र उपस्थितः अस्ति इत्येव चिन्तयामः। 10 जनाः भवेयुः छात्राः, 9 जनाः सन्ति, 10मः जनः कः इति चेत् एषः स्तम्भः इत्येव चिन्त्यताम्। एवं विनियुज्यताम् इति तदर्थप्रतीक्षणम् अधिक्षिपति स्म। एवं वदन् पद्मपादः तदर्थप्रतीक्षणं, तस्य निमित्तं वेट् करणं, तदर्थप्रतीक्षणं नाम गिरेः निमित्तं प्रतीक्षाकरणं यदस्ति तद् अधिक्षिपति स्म। अधिक्षिपति निन्दति, तद् असमीचीनं, तस्य निमित्तं किमर्थं वेट् करणीयं, तदर्थनिरीक्षणमस्ति किल, एतत् समीचीनं न इति अधिक्षिपति, निन्दति, अधिक्षिपति स्म। तदर्थं प्रतीक्षाकरणं वृथा इति सः निन्दति स्म, निन्दितवान्।